ीनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनीय नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि। श्रौत्राः इदानीं गतदिवसे वयं समिमुष्टौ इति सूत्रपर्यन्तं वयं दृष्टवन्तः। समिमुष्टौ इति सूत्रम् अस्माभिः अन्तिमं सूत्रम् आसीत्। तदनन्तरम् इदानीं परिन्योर्नीर्णोद्यूताभ्रेषयोः इति अग्रिमं सूत्रम्। इदानीम् एतत् सूत्रमस्ति। तत्र उपसर्गद्वयम् अनन्तरं धातुद्वयं तत्र अस्ति। तत्र परि अनन्तरं नि इति परिण्यौ इति अस्ति। तत्र वयं पश्यामः परिश्च निश्च परिश्च निश्च परिश्च निश्च तयोः इतरोत्तर द्वन्द्वः तत्र परिण्यौ परिणी इति अस्ति। तयोः इति परिण्यौ इति सप्तमी द्विवचनं परिण्योः इति। नीणोः इति अस्ति। नीश्च इञ्च इति नीणोः इति नी अनन्तरम् इन् इति नीण इति अस्ति। नी धातु इण् धातु। नीश्च इञ्च तयोः इतरेतरयोगद्वन्द्वः नीणौ इति अस्ति। तदनन्तरं पुनः द्यूतं च अभ्रेषश्च द्यूतं च अभ्रेषश्च तत्र किं भवति द्यूताभ्रेषे इति भवति। तयोः पुनः द्यूताभ्रेषयोः इति अस्ति। तत्र अभ्रेष इति शब्दः अस्ति। अभ्रेष इति एकः शब्दः तत्र उचितम् इत्यर्थः। तत्र अभ्रेषः इति कश्चन शब्दः किञ्चित् नवीनः शब्दः अत्र आगतः। अभ्रेषार्थे इति तस्य आशयः। तत्र अभ्रेषशब्दस्य अत्र परिपूर्वनयतेः निपूर्वाद् परिशब्दे पश्यतु परिशब्दे निशब्दे च उपपदे यथासङ्ख्यं नियः इणश्च धातोः खञ्जप्रत्ययः भवति इति द्यूताभ्रेषयोः इति तत्र अस्ति। द्यूते अभ्रेषे च विषये इति अस्ति। द्यूते अभ्रेषे अर्थात् अभ्रेष इत्युक्ते उचित आचरणम् इत्यर्थः। अभ्रेष शब्दस्य अयमर्थः उचित आचरणम् इत्यर्थः। तस्य उचित आचरणम् इत्यर्थे तत्र शब्दद्वयं तत्र उचिताचरणम् इति तस्य अर्थः अभ्रेष इति। द्यूत इति भवन्तः जानन्ति द्यूतक्रीडा तस्मिन् अर्थे च। तर्हि एवम् अर्थद्वये यथासङ्ख्यमस्ति। तर्हि कथं तस्य विवरणं करणीयं भवति? परि उपपदपूर्वक नि धातोः द्यूतार्थे नि उपपदे इण धातोः अभ्रेषार्थे च खञ्जप्रत्ययः भवति इति तत्र सूत्रार्थः भवति। एवं तत्र सूत्रार्थः भवति। तत्र यथासङ्ख्यमस्ति खलु। तर्हि सर्वं यथासङ्ख्यं परि अनन्तरं नि इति परि उपसर्गपूर्वक नि धातोः तस्मिन् अर्थे द्यूते अर्थे खञ्जप्रत्ययः भवति इति एकः विषयः। नि उपसर्गे इण धातोः अभ्रेषे अर्थे खञ्जप्रत्ययः भवति इति द्वितीयः विषयः। तत्र एवं पदार्थानाम् अनपचारः यथा प्राप्तकरणम् अभ्रेषः इति तत्र तस्य अर्थः। पश्यतु तत्र तस्य अर्थः दत्तः अस्ति। अभ्रेषविषयश्चेत् इत्यर्थः पदार्थानाम् अनपचारः अथवा यथा प्राप्तकरणम् अभ्रेषः यथा प्राप्तकरणम् अभ्रेषः इति अस्ति। तत्र क्रमप्राप्तस्य यदा तत्र यदा सामान्यतः एवम् अर्थः भवति। कः अर्थः भवति?
उचिताचरणम् इति वयम् अर्थं स्वीकुर्मः। उचिताचरणम् इति अर्थं स्वीकुर्मः। उचिताचरणम् इति विषयः। तत्र पश्यामः वयम् उदाहरणेन तत् स्पष्टं भवति। तर्हि सूत्रार्थः स्पष्टः। सूत्रार्थः एवमस्ति: परिशब्दे परिशब्दे निशब्दे च उपपदे यथासंख्यं नियः इणश्च धातोः खञ् प्रत्ययः भवति। नी धातु वयं जानीमः। अनन्तरम् इण् धातु इतः पूर्वमपि अस्माभिः दृष्टम्। इण् धातोः विषये इतः पूर्वमपि चर्चा जाता अस्ति। तेन कारणेन इदानीं धातोः परिचयः इति विषयः नास्ति। तत्र एवमस्ति। एकक्षणं यथा अहं पश्यामि एतयोः धातोः परिचयस्य आवश्यकता अस्ति इति अहं न पश्यामि। भवन्तः जानन्ति एतत्। इण केवलं द्रष्टव्यं चेत् अहं दर्शयामि। नी तु जानन्ति। एकक्षणम्। इण धातु इण गतौ अतादि धातु भवन्तः जानन्ति। एति इति रूपं भवति तस्य। एति इतः यन्ति इति रूपं भवति। इदं परिचितः एषः परिचितः धातुः इति अस्तु नाम। तर्हि परि उपसर्गपूर्वक नी धातु तस्मात् कथं भवति रूपं? तत्र परिणायेन शारान् हन्ति इति एकम् उदाहरणं तत्र पुस्तके दत्तमस्ति। परिणायेन अत्र पश्यतु। परि पूर्वान् नयतेः नी पूर्वात् इणश्च खञ् स्यात् क्रमेण द्यूते अभ्रेशे च विषये इति सूत्रार्थः। सूत्रार्थः तु स्पष्टः जातः। इदानीं परिपूर्वात् नयतेः इत्युक्ते परिपूर्वक नी धातोः निपूर्वात् इणश्च निपूर्वक इण धातोः खञ् स्यात् खञ् भवति क्रमेण यथासंख्यमनुदेश समानाम् इति क्रमशः अस्ति। तर्हि परि प्लस् नी प्लस् खञ् इति एकः विषयः। अनन्तरं नी प्लस् इन् प्लस् खञ् इति अपरः विषयः। अर्थः अपि भेदः अस्ति। प्रथमस्य अर्थः द्यूते इत्यर्थे, द्वितीयस्य अर्थः अभ्रेशे इत्यर्थे। तावत्पर्यन्तम् अभवत्। परिणायेन शारान् हन्ति इति परिणायः इति शब्दः। तत्र परिणायेन शारान् हन्ति इति यदा शाराः इति किं कमपि एतत् विषयः तत्र सर्वतः तस्य मारणं करोति इति परिणायेन इत्युक्ते तत्र एतत् सर्वं द्यूतसम्बन्धी विषयाः। तत्र तद् किं तत्र द्यूतक्रीडायां यदा अक्षाणाम् उपयोगं कुर्वन्ति तादृशसन्दर्भः द्यूतार्थः अस्ति। अत्र द्यूतक्रीडाविषये ममापि अधिकपरिचयः नास्ति इति अहं न जानामि तावत् किम् अस्ति इति तत्र। तस्मात् अत्र द्यूतक्रीडाविषयः अस्ति इति जानामि तावदेव। अत्र शब्दः अस्ति परिणायः इति शब्दः। परिणायः इत्यपि शब्दः अस्ति, परिणयः इत्यपि शब्दः अस्ति। परिणयः विवाहः भवति, परन्तु परिणायः इति द्यूतक्रीडासम्बन्धः भवति इति तत्र अर्थविशेषः। यदि द्यूतार्थः नास्ति तर्हि तत्र किं न भवति? द्यूतार्थः नास्ति चेत् तत्र खञ् प्रत्ययः न भवति। एतद्द्वयमपि एरच् इति सूत्रस्य अपवादः। एतत् विषयम् अयं विषयः एरच् इति अच् प्रत्ययस्य अपवादः अस्ति एषः। तर्हि अत्र पश्यतु। परि अनन्तरं यदा वयम् उदाहरणानि पश्यामः एकवारं तत्र एवं भवति। एकक्षणं। परि इति अस्ति। परि अनन्तरं किमस्ति? नी इति धातु अनन्तरं खञ् प्रत्ययः। परि नी अ इति भवति यथा पूर्वं। अत्रापि विशेषतया किमपि नास्ति। यदा वयं पूर्वं कृतवन्तः तदेव अत्रापि भवति। किं भवति? खञ् प्रत्ययः अनेन सूत्रेण अभवत्। परिण्योर्नीणोर्द्यूताभ्रेषयोः इति सूत्रेण अत्र खञ् प्रत्ययः। तदनन्तरं पुनः किं भवति? तत्र अचो ञिणिति इति वृद्धिः भवति।
अचोञणिति इति वृत्तिः भवति चेत् परि परि इति भवति, परि नै इति भवति, अ इति भवति, आदिवृद्धिः भवति, क्षम्यतां वृद्धिः भवति, आवादेशः आयादेशः भवति, आयादेशः भवति चेत् परि परि नाय इति भवति खलु, नाय इति भवति। नाय इति भवति, परिनाय इति नकारस्य णत्वं भवति। नकारस्य णत्वे तत्र किं भवति, परिणाय इति भवति, परिणाय इति भवति। तस्मात् सुप्रत्ययः ऋत्वे विसर्गे परिणायः इति रूपं भवति, परिणायः भवति। यदि यदि अत्र द्यूतार्थः नास्ति चेत् तत्र किं भवति, परिणयः इति भवति। द्यूतार्थः तदेव तत्र दलप्रयोजनं तत्र दत्तमस्ति, द्यूताभ्रेषयोः किम् इति अस्ति तत्र अन्ते, भवन्तः पश्यन्तु तत् द्यूताभ्रेषयोः तत्र एतस्य अर्थः समन्दात् नयनेन इति, परिणायेन इत्युक्ते समन्दात् नयनेन इत्यर्थः अत्र एवमस्ति। तत्र द्यूता तत्र पश्यतु, अन्यथा किं भवति, यदि द्यूतार्थः नास्ति चेत् परिणयः इति भवति। तत्र एरच् इति अच् प्रत्ययः भवति। अच् प्रत्ययः भवति चेत् तत्र अचोञणिति इति वृद्धिः न भवति, गुणः भवति, सार्वधातुक अर्थधातुकयोः इति गुणः भवति, परिणयः इति भवति। तत्र एवम् एवम् इति द्यूतार्थः अस्ति चेत् परिणायः इति शब्दः, अनन्तरं विवाहार्थः अस्ति चेत् परिणयः इत्यर्थः भवति। एवं परिणायः इत्यपि शब्दः अस्ति, परिणयः इत्यपि शब्दः अस्ति इति प्रथमम् उदाहरणं। द्वितीयम् उदाहरणमस्ति नि एषोऽत्र न्यायः इति एकं वाक्यं दत्तमस्ति। पश्य, अत्र न्यायः इति शब्दः, एषोऽत्र न्यायः, न्यायः इत्युक्ते उचितम् इत्यर्थः। न्यायम् इत्युक्ते उचिताचरणम्, एवमेवं न्यायमस्ति इति वयं वदामः, न्यायः इति उचिताचरणम् इत्यर्थः। तत्र किमस्ति, कथं भवति, नि उपसर्गपूर्वक इण् धातुः अस्ति। किमस्ति, नि उपसर्गपूर्वक इण् धातु, अनेन सूत्रेण खञ्जप्रत्ययः भवति, अनेन सूत्रेण खञ्जप्रत्ययः भवति। नि अनन्तरम् इ इति धातु, अनन्तरम् अन्यप्रत्ययः भवति। अन्यप्रत्ययः भवति चेत् तत्र कथं रूपं भवति, नि इ इति भवति, अन्यप्रत्ययः नि इति भवति। पुनः अत्रापि एवमेवं भवति, अन्यप्रत्ययः भवति चेत् ऐकारः भवति, वृद्धिः भवति, नै इ अनन्तरम् आ इति भवति, नै इ आ इति भवति। नै इ आ भवति चेत् आयादेशः भवति, आयादेशः भवति चेत् किं भवति, क्षम्यताम्, किञ्चित् कोशः ह्रस्वः खलु। नि इति अस्ति, नि इ इत्यस्य स्थाने ऐ इति भवति, अनन्तरम् आ इति भवति। ऐ इत्यस्य पुनः आयादेशः नि आय आय आ इति भवति। नि अनन्तरम् आ इको यणचि इति यणादेशः, तर्हि न्याय इति भवति। तस्मात् सुप्रत्ययस्य विसर्गे न्यायः इति रूपं भवति। एवं भवति। तर्हि न्यायः इति सुप्रत्ययस्य विसर्गे न्यायः इति रूपं तत्र भवति। एवं तत्र न्यायः इति भवति। यदि अयम् अर्थः अस्ति चेत्, अभ्रेषार्थः अस्ति चेत्, अभ्रेषार्थः इत्युक्ते उचितम् इत्यर्थः। यदि सः अर्थः नास्ति, न्ययः इति शब्दः भवति। न्ययः नाशः, न्ययः नाशः, न्ययः इत्युक्ते नाशः इत्यर्थः। तत्र एरच् इति अच् प्रत्ययः भवति। अत्र तस्य प्रत्युदाहरणं तत्र दत्तमस्ति, एतदस्ति न्ययः नाशः इत्यर्थः। न्ययः इत्युक्ते नाशः इति तस्य अर्थः भवति। एवं तत्र उदाहरणद्वयं तत्र एतेभ्यः दत्तं। परिणायः
अनन्तरं न्यायः इति। परिणायः इत्यत्र द्यूतार्थः, अनन्तरं अत्र न्यायः इत्यत्र उचितम् इत्यर्थे तथा प्रयोगः भवति इति उदाहरणद्वयम् अस्मिन् विषये चर्चितमस्ति। तदनन्तरम् इदानीं वयम् अग्रे गच्छामः। परावनुपात्यय इणः इति अग्रिमं सूत्रम्। परावनुपात्यय इणः इति तत्र अनुपात्ययः इति अस्ति। अनुपात्ययः तत्र अनुवृत्तिः अस्ति। अनुवृत्तिं पश्यामः वयं। अनुवृत्तिं पश्यामः 3-2 इदं सूत्रं परावनुपात्य परौ इति सप्तमी एकवचनम् अवनुपात्यये इति अवनुपात्यये इति न उपात्ययः अनुपात्ययः तस्मिन् इति अनुपात्यये इति। तत्र वस्तुतः अनुपात्ययः इति शब्दस्य कः अर्थः? क्रमप्राप्तस्य अनतिपातः अनुपात्ययः। क्रमप्राप्तस्य अनतिपातः, यदा क्रमेण यत् प्राप्नोति तस्य न उल्लङ्घनं, पर्यायरूपेण यद् भवति तत् इति अर्थः। तत्र पर्यायः इति एकैकस्य यदा यदा पर्यायः भवति, यदा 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 एकः वाच्मैन् भवति तर्हि तस्य एकस्य अनन्तरम् अपरः इति पर्यायः भवति, तद् अनुपात्ययः इति भवति। तत् क्रमशः यत् प्राप्नोति तस्मिन् इत्यर्थे क्रमप्राप्तः इत्यर्थे पर्यायः इति वयं वदामः। पर्यायेण आचरति। यदा कस्यचित् कुत्रचित् गुरुकुलमस्ति, तत्र गुरुसेवा करणीया, तर्हि गुरोः कृते किञ्चित् पुष्पाणि आनयति इति अस्ति, तर्हि पर्यायेण भवति। एकः एकदिनम् आनयति, अपरः अपरदिनम् आनयति इति एवं पर्यायः। तद् एवं भिन्नभिन्नसन्दर्भेषु तस्य अर्थः स्वीकरणीयः। तस्य किं भवति? क्रमप्राप्तस्य अनतिपातः। क्रमप्राप्तस्य क्रमेण प्राप्तं यदस्ति तस्य अतिक्रमः न भवति इति किम्? अनुपात्ययः इत्यस्य अर्थः। अनुपात्ययः इति परि इति उपसर्गः। तत्र परि इति उपसर्गः, खञ्जप्रत्ययः, कृत्प्रत्ययः अत्र विषयः। क्रमप्राप्तस्य अनिपातः अनुपात्ययः तव इति पर्यायः इति अस्ति। इण् धातु इति विषयः। अत्र इणः धातोः परिशब्दे उपपदे इण् धातोः खञ्जप्रत्ययः भवति। तत्र एवमस्ति। परिशब्दे उपपदे एवं काशिकां पश्यतु। परिशब्दे उपपदे इणः धातोः खञ्जप्रत्ययः भवति अनुपत्यये गम्यमाने। अनुपत्ययः गम्यमानः चेत्, अनुपत्ययार्थः गम्यमानः चेत् क्रमप्राप्तस्य उल्लङ्घनं यत्र न भवति तादृशसन्दर्भे इत्यर्थः। क्रमप्राप्तस्य उल्लङ्घनं यत्र न भवति तत्र इति तस्य आशयः एवमस्ति। तत्र पश्यतु, क्रमप्राप्तस्य अनतिपातः अनुपात्ययः इति परिपाटी इत्यर्थः। संस्कृते परिपाटी एषा परिपाटी इति, एषः पर्यायः इत्यर्थे एवं भवति। तत्र क्रमप्राप्तस्य अनतिपातः अनुपात्ययः परिपाटी इति। तव पर्यायः इति उदाहरणं। पर्यायः इति शब्दः, पर्यायः इत्यपि शब्दः अस्ति, पर्ययः इत्यपि शब्दः अस्ति। पर्यायः इति क्रमप्राप्तः इत्यर्थे पर्यायः। तव पर्यायः, भवतः पर्यायः अस्ति, इदानीं भवतः क्रमः अस्ति इत्यर्थः। तव पर्यायः इति तत्र अस्ति। पर्यायः इति शब्दः तत्र तव पर्यायः इत्यत्र पर्यायः इति अत्र उदाहरणं। पर्यायः इति उदाहरणं परि इति भवति। परि इति उपसर्गः, परि इति उपसर्गः इण् धातु। अनेन सूत्रेण अनुपात्ययः इत्यर्थे अनेन परावनुपात्यय इणः इति सूत्रेण खञ्जप्रत्ययस्य खकार ञकारयोः लोपे परि इ आ यथापूर्वम् अत्रापि भवति। परि अनन्तरम् इ इत्यस्य अचोयनिति इति सूत्रेण वृद्धि ऐ अनन्तरम् अ इति भवति।
ऐ इत्यस्य आयादेशः भवति परि आय अनन्तरम् ऐ परि प्लस आय पर्याय इको एणचि इति यणादेशः भवति चेत् तत्र पर्याय इति शब्दः भवति। तस्मात् सुप्रत्यये ऋत्वे विसर्गे पर्यायः इति शब्दः, सुप्रत्यये ऋत्वे विसर्गे पर्यायः इति तत्र शब्दः भवति। यदि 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 अयम् अर्थः नास्ति तर्हि तत्र पर्ययः इति भवति। कालस्य पर्ययः तत्र अतिपातः इत्यर्थः। पर्ययः इत्युक्ते अतिपातः। पर्ययः इत्यस्य आशयः भवति अतिपातः इत्यर्थः भवति। पश्यतु अत्र तत्र अनुपात्यये इति किमर्थम्? उत्तरं कालस्य पर्ययः अतिपात इत्यर्थः। कालस्य पर्ययः इति एरच् एरच् सूत्रद्वयमेव अत्र चलति। एकं तु दोरप् भवति, अन्यथा एरच् भवति। अत्र एरच् अच् प्रत्ययः भवति। तर्हि एवं तत्र पर्यायः इत्यपि रूपमस्ति, पर्ययः इत्यपि रूपमस्ति। तत्र पर्यायः इत्युक्ते क्रमप्राप्तस्य अनतिपातः, पर्ययः इत्युक्ते अतिपातः इत्यर्थः। कालस्य अतिपातः, कालस्य अतिपातः, कालस्य पर्ययः इत्युक्ते कालस्य अतिपातः इति तस्य अर्थः। एवं तस्य विवरणमस्ति। अग्रिमं सूत्रमस्ति, तावदेव तस्य विवरणं। समानविषयः व्युपयोः शेतेः पर्याये इति अस्ति। वि उपसर्गपूर्वक उप उपसर्गपूर्वक शी धातु। वि उपसर्ग शींगस्वप्ने वयं जानीमः। शींगस्वप्ने इतः पूर्वमपि दृष्टम् अस्माभिः। शींगधातु स्वप्ने शेते इति रूपम्। तर्हि तत्र व्युपयोः शेतेः पर्याये इति अस्ति। तत्र एवमस्ति, वि उपयोः सप्तमी द्विवचनं, वि उपयोः विश्च उपश्च, विश्च उपश्च, विश्च उपश्च तयोः इतरेतर योगद्वन्द्वः, विश्च उपश्च तयोः इतरेतर द्वन्द्वः किमस्ति? वि व्युपयौ इति भवति। व्युपयौ तयोः इति व्युपयोः इति सप्तमी द्विवचनम्। तदनन्तरं पुनः शेतेः इति पञ्चम्यन्तं, शेतेः इति पञ्चम्यन्तं, शेतेः इति पञ्चम्यन्तं शीधातोः इत्यर्थः। पर्याये इति सप्तमी एकवचनं, पर्यायार्थे। पूर्वोक्तार्थः पर्यायः अर्थः पर्यायार्थे। पूर्वं पर्यायशब्दः निष्पादितः, तदनन्तरम् इदानीं पर्यायशब्दस्य प्रयोगमपि कृतवान् आचार्यः। पर्याये इति तत्र पर्याये इत्युक्ते क्रमप्राप्त इत्यर्थः। व्युपयोः शेतेः पर्याये इति खञ्जप्रत्ययः खञ् इति अनुवर्तते, कृत् इति अनुवर्तते। प्रत्ययः परश्च आद्युदात्तश्च धातोः भावे अकर्तरि च कारके संज्ञायाम् इत्यादि सर्वविध। अकर्तरि कारके इति वयं जानीमः। अकर्तरि कारके अनन्तरं भावे, एतयोः अर्थयोः एव अयं विधिः चलति। तदपि पूर्वमुक्तं। तद् वारं वारम् अहं न वदामि, सर्वसूत्रेषु तद् योजनीयम्। अकर्तरि कारके भावे च खञ्जप्रत्ययः भवति इति सर्वत्र योजनीयम्। एतद् अन्तिमपर्यन्तं कृत्यल्लुटो बहुलपर्यन्तम् एतद् भवति इति वयं पूर्वं दृष्टवन्तः। कृत्यल्लुटो बहुलम् इति सूत्रपर्यन्तम् एतस्य अनुवृत्तिः अस्ति। कस्य अधिकारः अस्ति? तत्र अकर्तरि च कारके अनन्तरं भावे इति अस्ति, भावे इति अस्ति। तर्हि अत्र पश्यामः वयं एवमस्ति, वि उपयोः इति व्युपयोः शेतेः पर्याये इति वि इति काशिका, वि अनन्तरम् उप इत्येतयोः उपपदयोः शेतेः धातोः खञ् प्रत्ययः भवति पर्याये गम्यमाने इति अस्ति। वि उप इत्येतयोः उपपदयोः शेतेः धातोः खञ् प्रत्ययः भवति पर्याये गम्यमाने इति
एकः एतस्य सूत्रस्य अर्थः अस्ति एवं। तव विषायः इति अस्ति। तव विषायः, मम विषायः इत्यादि प्रयोगः भवति। तत्र एवमस्ति, तव विषायः इत्युक्ते यदा भवताम् इदानीं निद्रायाः पर्यायः इति, यदा यदा एवं भवति, कुत्रचित् यदा सेवकाः भवन्ति, तत्र एकस्य ड्यूटी समाप्तम्, इदानीम् अपरः एकं वदति इदानीं भवतः निद्राकालः इदानीम् इति, तव विषायः, अथवा इदानीं मम विषायः, मम निद्राकालः इति। एवमेवं तत्र अपरम् उदाहरणमपि अस्ति, तत्र तव राजोपशायः, तव राजोपशायः अर्थात् यदा राज्ञः सेवकः भवति, इदानीं भवतः तत्र एतदस्ति, भवतः राज्ञः सेवा करणीया, इदानीं भवतः राज्ञः प्रकोष्ठे वा, राज्ञः समीपे वा, राज्ञः बहिः वा निद्रा करणीया इदानीम् इति। एवं तव राजानं, तव राजोपशायः इति। एवं भिन्न भिन्न उदाहरणानि तत्र दत्तानि सन्ति। तव विषायः, मम विषायः, तव राजोपशायः इति। तत्र राजानम् उपशयितुं पर्यायः इत्यर्थः। एवं भवति, उपशयितुं पर्यायः इति भवति। अन्तःपुरे पुरातनकालः यदा राज्ञः पत्न्यः अपि बह्व्यः सन्ति तर्हि तत्रापि अयं प्रयोगः भवति। तव राजानम् उपशायते इत्यपि प्रयोगः तत्रापि भवितुम् अर्हति। एतद् सिद्धान्तकौमुदीकालः अस्ति खलु, तर्हि सिद्धान्तकौमुदीकालः इति इदानीन्तनकालः नास्ति, तर्हि तदुदाहरणं तस्मिन् अर्थेपि भवितुम् अर्हति। तव राजोपशायः इति एकं शब्दं पश्यामः, तत्र वि अनन्तरम् उप इति एकं पश्यति चेत् अपरमपि समानमस्ति। विषायः इति रूपं, विषायः इति अस्ति। वि इति उपसर्गः, अनन्तरं शी धातु, वि इति उपसर्गः, शी धातु, शी धातोः इदं रूपं भवति वि अनन्तरं शी। इदानीं भवन्तः अपि कर्तुं शक्नुवन्ति, मया एतत् दर्शनीयम् इति किमपि नास्ति। खञ्जप्रत्ययः भवति, खञ्जप्रत्ययः भवति वि। इदानीं किं भवति अत्र, अचोजनिति वि अनन्तरं किं भवति, शै, शै भवति, अभवति। विषाय, शै इत्यस्य ऐ इत्यस्य स्थाने आयादेशः विषाय इति भवति। विषाय न विषाय भवति, विषाय इति भवति। तस्मात् सुप्रत्ययरुक्ते विसर्गे विषायः इति रूपं भवति। विषायः इति तत्र प्रक्रिया भवति। एवमेव तत्र अस्ति, एतद् तव विषायः वा, अनन्तरम् अस्य विषाय इत्यस्य स्थाने यदा वि इत्यस्य स्थाने वयम् उप इति कुर्मः, उपशायः इति भवति। बस् तावदेव, उपशीति उपशायः इति भवति, अन्यत् किमपि तत्र नास्ति। उपशायः इति उपशायः इति तावदेव अस्ति। तर्हि एवं एतद् उदाहरणद्वयं तत्र दृष्टमस्माभिः। तदनन्तरं पुनः अग्रे गच्छामः वयं। तत्र किमस्ति, पर्यायः इति अर्थः किमर्थम् इति पृष्टः। पर्यायार्थः यदि नास्ति चेत् तत्र सामान्यः कथं भवति प्रयोगः, उपशयनम् इत्येव प्रयोगः भवति। उपशयः इति उपशयनम् इत्यर्थः। अत्र पश्यतु, यदा विषयः तत्र पश्यतु, पर्याये इति किमर्थम् इति अस्ति। तर्हि यदि पर्यायार्थः नास्ति तर्हि तत्र खञ्जप्रत्ययः न भवति, खञ्जप्रत्ययः तत्र न भवति। तत्र किं भवति, शयः इति भवति। तत्र खञ्जप्रत्ययः न भवति, अच् प्रत्ययः भवति। अत्र एरच् इति अच् प्रत्ययः भवति। तत्र संशयः इत्यर्थः। विषयः नाम संशयः इत्यर्थः। विषयः नाम संशयः इत्यर्थः।
अनन्तरम् उपशयः इत्युक्ते समीपशयनम् इति। अत्र पर्यायार्थः नास्ति, उपशयः इत्युक्ते समीपशयनम् इत्येव अर्थः अस्ति, तस्य एषः अर्थः नास्ति, पर्यायः इत्यर्थः तत्र नास्ति। एवं एवं विषयः इत्यपि रूपमस्ति, विषायः इत्यपि रूपमस्ति। विषायः इत्यत्र अयमर्थः भवति पर्यायः इति, विषयः इत्यत्र सः अर्थः नास्ति, संशयः इत्यर्थः भवति। उपशयः इति समीपशयनम् इत्यर्थः भवति। एवं तस्य अग्रिममस्ति हस्तादाने चेरस्तेये इति। चेः अस्तेये इति पदच्छेदः करणीयः। हस्तादाने चेरस्तेये इति सूत्रं, हस्तादाने चेरस्तेये इति सूत्रं, हस्तादाने चेः अस्तेये इति त्रिपदं सूत्रं। हस्तादाने चेः अस्तेये इति त्रिपदं सूत्रमस्ति, त्रिपदं सूत्रमेतत्। हस्तादानम् इति अस्ति, हस्तेन आदानं ग्रहणं, हस्तादानं, हस्तेन ग्रहणम् आदानम् इत्यर्थे तत्र हस्तादानम् इति, तस्मिन् इति हस्तादाने इति सप्तमी एकवचनं, हस्तादाने। चेः ची धातोः इत्यर्थः। चेः इत्युक्ते तत्र ची धातु, ची धातोः इत्यर्थः। यदा चिन्यचयने इति धातु, चिन्यचयने, चिनोति वयं जानीमः, तदितः पूर्वं मया दर्शितं, ची धातु चिन्यचयने इति। पश्यतु अत्र चिन्यचयने इति पश्यतु, एतद् धातुः अस्ति, चिन्यचयने इति अस्ति। ची धातोः तत्र किं भवति, हस्ताधाने चेः इति अस्तेये इति। अस्तेये इत्यत्र स्तेयः नाम चौर्यं, न स्तेयम् अस्तेयं। यत्र चौर्यम् इत्यर्थः नास्ति चेत् हस्तेन ग्रहणं द्विधा भवति, एकं तु चौर्यमपि भवति, एकं तु क्रमप्राप्तमपि भवति, अर्थात् योग्यमपि। हस्तेन ग्रहणं सर्वत्र योग्यमिति न भवेत्, हस्तेन आदानं कुत्रचित् चौर्यं, चौर्येपि हस्तेन आदानमेव भवति। तस्मात् तत्र अर्थः क्लियर्, स्पष्टमस्ति, अस्तेये इति, अस्तेये इति अस्ति। अस्तेये इत्युक्ते न स्तेयम् अस्तेयं, तस्मिन् अस्तेये। तर्हि हस्तादानम् इत्यनेन प्रत्यासक्तिः आदेयस्य लक्ष्यते इति उक्तम्। अर्थात् हस्तादाने इति शब्देन प्रत्यासक्ति, तत्र यदा हस्तेन ग्रहणम् इत्युक्ते यदा तद् एषः अपि अर्थः अस्ति। कः अर्थः अस्ति, यदा एवमस्ति, हस्तेन आदानम् इत्यस्य प्रत्यासक्तिः आदेयस्य लक्ष्यते, अर्थात् यत्किमपि वस्तुविशेषः आदेयः अस्ति तस्य अत्यन्तसामीप्यमपि अत्यन्तनैकट्यमपि दर्शयति। हस्तेन स्वीकरणं कस्य भवति, अरे भवान् हस्तेन स्वीकरोतु इति वयं वदामः इत्युक्ते तस्य पार्श्वे अस्ति इत्यर्थः, प्रत्यासक्ति इति। प्रत्यासक्ति इत्युक्ते तस्य अत्यन्तसमीपविद्यमानत्वं। भवान् हस्तेन तत् स्वीकरोतु इति एकः पार्श्वे उपविशति, तस्य पार्श्वे किमपि वस्तुविशेषः अस्ति, वयं वदामः खलु, अरे तं वस्तुं भवान् किञ्चित् हस्तेन गृह्णातु, हस्तेन स्वीकरोतु इत्युक्ते यदा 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 आम्रवृक्षः अस्ति, यदि आम्रफलं किञ्चित् अधः पर्यन्तम् अस्ति चेत् वयं किं वदामः, हस्तादानं, हस्तेन गृह्णातु इति वदति। तद् तत्र एव पुष्पाणि स्वीकुर्वन्ति, तत्सर्वं तत्र आगच्छति, तत्सर्वं तस्य अन्तः प्रत्यासक्ति इत्यर्थः। हस्तादानग्रहणेन प्रत्यासक्तिः आदायस्य लक्ष्यते। हस्तादानग्रहणेन आदेयस्य प्रत्यासक्तिः लक्ष्यते इत्यर्थः। असामीप्यं दर्शयति, समीपत्वं दर्शयति इति। तद् दर्शयति इत्युक्ते हस्तेन तत्र यदा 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 वृक्षस्य उपरि गत्वा वृक्षम् आरुह्य यदा गृह्णातव्यं चेत् हस्तादेयं न भवति, तद्भिन्नं भवति। यदा अधः स्थित्वा यत् स्वीकरोति तद् हस्तादेयं भवति इति तस्य आशयः। अस्तु, पर्याप्तमात्रं विवरणम् अभवत्। प्रत्ययः परश्च आद्युदात्तश्च धातोः इति तत्र एतत् सर्वं तस्य यथा पूर्वं तत्र अधिकारः। हस्तादाने गम्यमाने,
हस्तादाने गम्यमाने चिनोतेः धातोः तत्र घञ्प्रत्ययः भवति न चेत् स्थेयं चौर्यं भवति। यथा विना चौर्यं यत्किमपि स्वीकरोति तत् तद् तत्र तस्य आशय यदि सः अर्थः अस्ति चेत् तत्र किमस्ति ची धातोः किं भवति खञ्प्रत्ययः भवति। खञ्प्रत्ययः एरचित्यस्य अपवादः एषः। एरचित्यस्य एवं चौर्यार्थः नास्ति चेत् इति अस्ति। अनन्तरं हस्तादानमपि आवश्यकम्, उभयमपि अस्ति। हस्तादाने गम्यमाने अनन्तरम् अस्ते अर्थे चौर्यं न भवति इति अस्ति। यदा तत्र एवमस्ति, उभयदापि अर्थमस्ति। तत्र स्थेयमपि न भवति, अनन्तरं हस्तादानमपि भवति, तत्र भवति। यदा प्रचायः इति भवति, अन्यथा प्रचयः इति भवति, यदा हस्तादान, यदा उदाहरणं पुष्पप्रचायः इति भवति। तत्र हस्तादानमपि अर्थः अस्ति, चौर्यमपि नास्ति। मम उद्यानस्य पुष्पाणि अहं स्वीकरोमि चेत् तत्र हस्तपुष्पप्रचायः। प्रातःकाले बहवः एवं वाकिङ्ग् इति निर्गच्छन्ति गृहतः, अनन्तरम् अस्य कस्यापि गृहस्य पुष्पाणि अपि तत्र ते अपि स्पृहयति। तर्हि तत्र तद् वृक्षप्रचायः नास्ति, पुष्पप्रचयः अस्ति। सा तदेकया दृष्ट्या चौर्यमेव अस्ति, स्थेयमेव अस्ति। कारणम् अन्यान् पृष्ट्वा न कुर्वन्ति, तस्य गृहतः गत्वा गृहस्य पार्श्वे ये पुष्पाणि भवन्ति तानि पुष्पाणि स्वीकृत्य गृहम् आगत्य पूजां कुर्वन्ति। तद्वस्तुतः पुष्पप्रचयः अस्ति, प्रचायः नास्ति। किमर्थं? तत्र स्थेयमस्ति, तत् चौर्यमस्ति। विना पृष्ट्वा कस्यचित् गृहात् किमपि स्वीकरोति तत् चौर्यमेव अस्ति, तत् अनुमतं नास्ति। परन्तु तत् चौर्यमिति वयं न गणयामः, तदस्माकं किमस्ति धर्मः इति चिन्तयामः। अन्यस्य गृहात् पुष्पाणि स्वीकृत्य स्वगृहम् आनीय पूजां कुर्मः इति तदस्माकं रैट्, अधिकारः इति चिन्तयन्ति जनाः। परन्तु तत्र तद् योग्यं नास्ति। प्रचायः अस्ति, सः प्रचायः अस्ति, परन्तु कुर्वन्ति व्यवहारः। पुष्पप्रचायः। तर्हि ची धातोः प्रक्रिया तु समाना अस्ति। प्रक्रियाविशेषः किम् अस्ति तत्र? यदा प्रचायः इति भवति, चिञ्चयने ची प्र उपसर्गपूर्वक ची धातोः इदानीम् अनेन सूत्रेण खञ्प्रत्ययः प्र उपसर्गपूर्वक ची धातोः तत्र वृद्धिः भवति चेत् चै इति भवति। अनन्तरम् आयादेशे किं भवति? प्रचाय इति भवति। सुप्रत्ययरुत्वे विसर्गे प्रचायः इति भवति। पुष्पस्य प्रचायः, पुष्पप्रचायः इति सन्ति। पुष्पस्य वा पुष्पाणां बहुवचनं करोति। एकं पुष्पमपि कुर्वन्ति। यदा विशिष्टं पुष्पं चेत् एकं पुष्पं भवति, सामान्यपुष्पाणि च पुष्पाणि भवन्ति। यदा पुष्पाणां प्रचयः इति पुष्पप्रचयः इति उपपदसमासः, षष्ठीतत्पुरुषसमासः। पुष्पाणां प्रचायः षष्ठीतत्पुरुषः पुष्पप्रचायः इति भवति। पुष्पप्रचायः इति। यदा हस्तादाने किम् इति पृष्टं, हस्तग्रहणे प्रत्यासक्तिः नास्ति चेत् किं भवति? प्रचयः इति भवति। यदा तस्यैव विषये अत्र दत्तमस्ति, भवन्तः पश्यन्तु। तत्र यदा हस्तादाने इति किमर्थम् इति, हस्तस्य स्वीकर्तुं यदा पश्यतु, वृक्षाग्रस्थानां फलानां यष्ट्या प्रचयं करोति इति प्रयोगः। पश्यतु, तत्र एवं प्रयोगः भवति। वृक्षाग्रस्थानां फलानां, तत्र वृक्षस्य उपरि अस्ति फलं, तर्हि किमपि एकं दण्डं स्वीकृत्य फलानां यष्ट्या प्रचयं करोति। फलं यदा वृक्षस्य अग्रभागे फलानि सन्ति तर्हि हस्तेन स्वीकर्तुं न शक्यते। तर्हि किं कुर्वन्ति भवन्तः? एकदण्डमानीय, यष्टि इत्युक्ते दण्डमानीय तेन दण्डेन तस्य प्रचयं करोति फलानां। तदेव तत्र प्रचयः इति प्रयोगः। एरच् भवति तत्र खञ्प्रत्ययः न भवति। खञ्प्रत्ययः न भवति इति कृत्वा तत्र गुणः भवति, अयादेशः प्रचयम् इति रूपं भवति। प्रचयः प्रचि आ ची इत्यस्मात्
सार्वधातुकार्थधातुकयोः इति गुणः भवति प्रचे अयादेशः प्रचय इति रूपं भवति। अस्तेये किम् इति अस्तेये किम् इति अत्र अस्तेय अर्थः अपि आवश्यकः। हस्तग्रहणयोग्यमस्ति, हस्तादानं शक्यते, परन्तु चौर्यमस्ति। चौर्यमस्ति चेत् प्रचयः इत्येव भवति। पुष्पप्रचयः चौर्येण इति पृच्छति। प्रचय चौर्येण पुष्पप्रचयम् इति, पुष्पप्रचयं चौर्येण इति अस्ति तत्र। अस्तेये किम् इति अस्ति। पुष्पप्रचयः चौर्येण इति अस्ति उदाहरणं। पुष्पप्रचयं चौर्येण इति तत्र दृश्यते। पुष्पप्रचयः चौर्येण तत्र पश्यतु, तत्र चौर्यं भवति। चोरः पुष्पाणां चोरणं कुर्वन्ति, पुष्पाणां चोरणं कुर्वन्ति इति अस्ति। पुष्पाणां चोरणं कुर्वन्ति इत्यत्र किं भवति, तत्र प्रचयः इति प्रयोगः भवति। प्रचयः इति प्रयोगः। पुष्पप्रचयः चौर्येण इति तत्र प्रयोगः। प्रचयः इति ह्रस्वः इति एतावत् तस्य तत्र विषयः अस्ति। तदनन्तरं पुनः अग्रिमसूत्रमस्ति निवासचिति शरीरोपसमाधानेष्वादेश्च कः इति अग्रिमं सूत्रम्। तत्र किञ्चित् दीर्घं सूत्रमस्ति, परन्तु तत्र शब्दानां निपातनं खञ्जप्रत्ययः भवति। तत्र एवमस्ति, किं किमस्ति, निवासचिति शरीर उपसमाधानेषु। उपसमाधानं नाम राशीकरणम् इत्यर्थः। एकत्र अनेन राशीकरणम्, उपसमाधानं नाम राशीकरणम् इत्यर्थः। तत्र निवासचिति शरीर उपसमाधानेषु आदेः च कः इति तत्र विग्रह, तत्र पदच्छेदः। निवासश्च चितिश्च शरीरं च उपसमाधानं च तेषाम् इतरेतरयोगद्वन्द्वः निवासचिति शरीरोपसमाधानानि इति। निवासश्च चितिश्च शरीरं च उपसमाधानं च तेषाम् इतरेतरयोगद्वन्द्वः निवासचिति शरीरोपसमाधानानि तेषु इति निवासचिति शरीरसुपसमाधानेषु इति सप्तमी बहुवचनम्। आदेः इति षष्ठी एकवचनं, च इति अव्ययं, च इति क इति प्रथमा एकवचनं। चेः इति अनुवर्तते पूर्वसूत्रात्, खन्य इति अनुवर्तते, अनन्तरं कृत् इति अनुवर्तते। अनुवृत्तित्रयं। चेः ची धातोः एव विषयः, अनन्तरं खन्यप्रत्ययः, अनन्तरं कृत् प्रत्ययः इति अस्ति। कृत् प्रत्ययः भवन्ति। प्रत्ययः परश्चाद्युदात्तश्च धातोः भावे अकर्तरि चकारके इत्यादि सर्वं तत्र यथापूर्वं तत्र भवति इत्यर्थः। तत्र इदानीं चेः इत्येव तत्र उदाहरणानि पश्यामः। तत्र सूत्रार्थः तु एवं भवति, निवासः चिति, चिति इति चयनं, चिति अनन्तरं शरीर अनन्तरम् उपसमाधान राशीकरणम् एकत्रीकरणम् राशीकरणम् उपसमाधानम् इत्युक्ते राशीकरणम् एकत्रीकरणम् इत्यर्थः। तर्हि एतेषु अर्थेषु ची धातोः खञ्जप्रत्ययः भवति। अनन्तरं धातोः आदिवर्णस्य स्थाने ककारादेशः भवति। ककारादेशः भवति इत्यर्थः। तत्र एवमस्ति काशिकायां चेः इत्येव तत्र एतत् पश्य एवं येषु इत्युक्ते एतेषु अर्थेषु येषु चिनोतेः खञ्जः स्यात् आदेः च ककारः इति सिद्धान्तकौमुद्यां। येषु इत्युक्ते एतेषु निवासचिति शरीर उपसमाधानेषु चिनोतेः ची धातोः खञ्जप्रत्ययः स्यात्। पुनः किमस्ति, आदेश्य चकारस्य स्थाने ककारादेशः भवति। उपसमाधानं राशीकरणं तच्च धात्वर्थः इति तस्य उक्तं। तद् मया उक्तं राशीकरणम् इति अस्ति। तत्र पश्यतु, एकैकस्य वयम् उदाहरणं पश्यामः। उपसमाधानं राशीकरणं तच्च धात्वर्थः अन्ये प्रत्ययार्थश्च इति कारकस्य उपाधिभूताः। यदा तत्र निवासः भवतु,
चिति वा भवतु शरीरं वा भवतु तत्सर्वं वस्तुतः प्रत्ययार्थः भवति। तत्र प्रत्ययेन तत्र अर्थः भवति। केवलम् उपसमाधानम् इत्यत्र राशीकरणम् इत्यत्र धात्वर्थः भवति छि इत्यस्य। एवं तत्र भवति। उपसमाधानमिति इकठ इति एकत्रीकरणम् इत्यर्थः। तत्र एकैकम् उदाहरणं वयं पश्यामः। प्रथम उदाहरणमस्ति, टेक्स्ट् पश्यामः। पश्यतु, येषु चिनोतेः कन्यस्यात् आदेश ककारः उपसमाधानं राशीकरणं तच्च धात्वर्थः इति। उपसमातस्य धात्वर्थः। अन्ये प्रत्ययार्थस्य कारकस्य उपाधिभूताः। अन्ये कारकस्य उपाधिभूताः प्रत्ययार्थस्य कारकस्य उपाधिभूताः इति। प्रत्ययार्थः तत्र कारकमस्ति, कारकस्य उपाधिभूताः भवन्ति इत्यर्थः। तत्र प्रत्ययार्थस्य उपाधि अस्ति तत्सर्वं। पश्यामः एकैकम् उदाहरणं वयं तदा अवगन्तुं शक्यते। प्रथमं तु निवासे इत्यस्य उदाहरणमस्ति। काशीनिकायः इति अस्ति। काशीनिकायः, काशीनिकायः इत्युक्ते तत्र कः अर्थः अस्ति? काश्यां निवसति इत्यर्थः काशीनिकायः। अत्र पश्यामः किमपि अस्ति वयम्। उपाधिभूताः इति विशेषणीभूताः इत्यर्थः। विशेषणीभूताः इत्यर्थः। तत्र काशीनिकायः यथा पश्यतु, अत्र कारकस्य विशेषणमस्ति। निचीयते मोक्षः अत्र इति अधिकरणार्थे खञ्जप्रत्ययः भवति, तदेव विशेषणं। मोक्षार्जनस्य निवास इत्यर्थः। अत्र काशीनिवासः, काशीनिकायः इति प्रयोगः भवति। काशीनिकायः इत्युक्ते निचीयते मोक्षः अत्र। अत्र मोक्षं प्राप्नोति, अत्र मोक्षस्य चयनं भवति, मोक्षं प्राप्तुं शक्नोति। निचीयते मोक्षः अत्र इति अधिकरणे खञ्। काशी मोक्षार्जनस्य निवासः इत्यर्थः। काशी मोक्षं ये प्राप्तुम् इच्छन्ति ते काश्यां निवसन्तु इति तस्य आशयः। काशीनिकायः इति प्रयोगः। तत्र पश्यामः वयम् इदानीं तस्य प्रक्रिया कथं भवति। निकायः इत्यस्य कथं भवति इत्युक्ते तत्र नि इति उपसर्गः, तस्मात् ची धातु अनेन सूत्रेण खञ् प्रत्ययः इति अभवत्। अनन्तरं तत्र किमुक्तं? ची इत्यस्य धातोः आदेः ककारादेशः भवति इति उक्तं। धातोः आदेः ककारादेशः भवति चेत् नि की अ इति भवति, रैट्? नि की अ भवति। अनन्तरं सर्वं यथा पूर्वं नि भवति, अनन्तरं तत्र वृद्धि भवति, कै भवति, अनन्तरम् आ भवति, अनन्तरम् आयादेशः भवति, निकाय इति भवति। तस्मात् सुप्रत्ययविसर्गे निकायः इति रूपं भवति। निकायः इति, निकायः इत्युक्ते निवासः इत्यर्थः। निकायः इत्युक्ते निवासः इत्यर्थः। एकम् उदाहरणम् अभवत्। द्वितीयम् उदाहरणमस्ति चिति। यज्ञसम्बन्धी विषयः अस्ति, तद् यागेन सह सम्बन्धी विषयः अस्ति चिति इति। तत्र किमस्ति? चिति इति तस्य उदाहरणं किमस्ति? चिति इत्यस्य आकायः इति उदाहरणम्। आकायम् अग्निं चिन्वीत इति वाक्यम्। आकायम् अग्निं चिन्वीत, निवासे इत्यस्य अभवत् काशी चितौ। आकायम् अग्निं चिन्वीत इति अस्ति। मन्त्रस्य भागः। तत्र चयनस्य अग्निचयनं भवति खलु, चयनस्य अग्नि भवति, तस्य स्थानम् इत्यर्थः। आकायः, आकायमग्निं चिन्वीत इति तत्र एवमस्ति। आकायशब्दः चितिविषयः। आकायमग्निम् आचीयन्ते इति कर्मणि खञ् इति भवति। आचीयते इति कर्मणि खञ् भवति। तर्हि आकायः इति अत्र समानमेव। तत्र नि इत्यस्य स्थाने किं करणीयम् अस्माभिः? आ इति करणीयमस्ति, तावदेव, अन्यत् किमपि नास्ति। नि इत्यस्य स्थाने आ, एवम् आकायः
एवं भवति, रूपम् अभवत्। आकायः, आकायः इति भवति, एवं तत्र रूपं भवति आकायः इति। एवं तदुदाहरणं समाप्तं। चतुर्थम् उदाहरणमस्ति, तृतीयम् उदाहरणमस्ति शरीरे। चीयते अस्मिन् आस्थ्यादिकम् इति कायः। अत्र अत्र संग्रहणं भवति इति, अस्त्यादीनां संग्रहणमस्ति खलु शरीरे, तस्मादेव तत्र तस्य कायः इति शरीरस्य पर्यायवाचकशब्दः अस्ति कायः। कायः इत्युक्ते शरीरं। किमर्थं कायः इति शब्दः? तस्य आशयः चीयते अस्मिन् अस्त्यादिकम्, अर्थात् अस्मिन् शरीरे अस्त्यादीनां संग्रहः अस्ति, संग्रहणमस्ति। तेन कारणेन अयं शब्दः कायः इति शब्दः, कायः इति शब्दः भवति। तत्रापि एवमेव ची ची भवति, तस्य पुनः अ खञ्जप्रत्ययः भवति चेत् तत्र कै अनन्तरम् एवं रूपं कायः इति रूपं भवति। कायः इत्यस्य अर्थः तत्र दत्तः अस्ति। कायः इति किमर्थं कायः इत्युच्यते इति चेत् तत्र तत्र भवन्तः पश्यन्तु, शरीरे चीयते अस्मिन् आस्थ्यादिकम्, अस्त्यादिकानां संग्रहणं भवति इति तत्र कायः। तर्हि एतत् त्रयमपि वस्तुतः कारकार्थे, एतत् त्रयमपि कारकार्थे। अपरम् अन्तिम उदाहरणं धात्वर्थे अस्ति। कारणम् अत्र प्रथम उदाहरणं निवस्यते अस्मिन्, एतत् सर्वं तत्र अधिकरणार्थे अस्ति, एतत् सर्वमपि कारकार्थे अस्ति। समूहे इत्यस्य गोमय निकायः इति, गोबर, गोमयः नाम गोबर इति वदति, गोमयः, गोमयस्य निकायः, गोमयस्य निकायः इति गोमय निकायः इति राशीकरणं। यदा कृषिक्षेत्रेषु सर्वत्र किं भवति, गोमयमानीय एकत्र स्थापयति, तदेव गोमय निकायः इति अस्ति। तत्र गोमय निकायः इति, गोमयानां निकायः इति समूहे गोमय निकायः। अत्र निकाय शब्दः पूर्वम् अस्माभिः दृष्टः, तेन कारणेन इदानीं विशेषतया वक्तव्यं नास्ति। गोमयस्य निकायः इति, तत्र गोमय निकायः इति षष्ठीतत्पुरुषसमासः। गोमयस्य निकायः गोमय निकायः इति अस्ति। एवं तत्र येषु किम् इति प्रश्नः, येषु किम् इति अस्ति, अर्थात् एतेषु अर्थेषु एव इति किमर्थम् इति तत्र दलप्रयोजनं। तर्हि चयः इति भवति, तत्र चयः इति भवति। एवं तदुक्तं, तत्र वयं जानीमः, तत्र तु एरच् इति सूत्रेण अच् प्रत्ययः भवति, तर्हि चयः। इदानीं तत्र सूत्रे एवं आदेः इति शब्दस्य प्रयोजनं किम् इति, चहक्कः इति वक्तुं शक्यते। निवास चिति शरीर समाधानेषु चहक्कः इति वक्तुं शक्यते। आदेः चकारस्य कः इति वक्तुं तत्र चकारः एकः एव अस्ति खलु इति एकः प्रश्नः अस्ति। अर्थात् चहक्कः इति वक्तव्ये आदेः इत्युक्तिः तु यङ्लुक्यादेः एव यथा स्यात् इति तत्र एवमस्ति। तत्र आदेः इति किमर्थम् इति प्रश्नः। आदेः चकार, ची इत्यत्र एक एव चकारः अस्ति खलु, ची इत्यत्र एक एव अकारः भवति चेत् आदि अकारः स एव, अन्ताकारः अपि स एव अस्ति। तर्हि पुनः विशेषतया आदेः चकारस्य इति किमर्थम् इति प्रश्नः। तस्य उत्तरमस्ति यङ्लुकन्तप्रकरणे तदा तत्र चकारद्वयं भवितुम् अर्हति। तत्र तदर्थमेव यदा एवमस्ति, ची धातुः भवति, तस्य यङ्लुक् प्रयोगः भवति इति चिन्तयतु। यङ्लुक् प्रयोगे धातोः एकाचो हलादेः क्रिया समविहारे यङ् इति यङ् प्रत्ययः भवति। यङ् प्रत्ययः भवति चेत् तस्य धातोः द्वित्वं भूत्वा तत्र कथं भवति, तत्र एतत् एकं दर्शयामि अहं। यदा ची धातुः भवति, ची धातोः यङ् प्रत्ययः भवति, या यदि यङ् प्रत्ययः भवति चेत् तत्र नियमः अस्ति, किं भवति, तत्र कः नियमः अस्ति, तत्र यङ् प्रत्ययः भवति चेत्
तत्र संज्ञकः इति सूत्रेण तत्र किं भवति द्वित्वं भवति द्वित्वं भवति चेत् पश्यतु अत्र ची अनन्तरं ची अनन्तरं ची ची या इति भवति ची ची या इति भवति राइट ची ची या इति भवति चेत् तत्र पुनः एकस्य चकारस्य गुणः भवति अभ्यासस्य गुणः भवति अभ्यासस्य गुणः भवति चेत् किं भवति चे ची अनन्तरं या इति भवति चेचि या इति भवति तत्र खञ्जप्रत्ययः भवति खञ्जप्रत्ययः भवति चेत् आ भवति यङ् लुक् भवति यङ् लुक् भवति चेत् लुक् लोपः भवति तर्हि चे ची चे ची अ इति भवति पश्यतु तत्र एवमस्ति चे ची अ इति स्थिते तत्र इदानीं किं भवति इदानीम् अत्र चकारद्वयमस्ति यदि वयं केवलं चकारस्य ककारः इति वयं वदामः इति गोमयानां निकेचायः इति प्रयोगः गोमयानां निकेचायः इति यङ् लुक् प्रयोगः यत्र एक नि उपसर्गः अपि भवति नि उपसर्गः अपि भवति नि चे ची इदानीं कस्य चकारस्य इदानीं किं ककारादेशः करणीयः प्रश्नः स्पष्टः अस्ति आचार्यस्य आदेः चकारस्य इति किमर्थम् उक्तवान् आचार्यः अत्र चकारद्वयमस्ति यङ् लुक् प्रकरणे तर्हि यदि केवलं चकारस्य ककारः इति भवति चेत् नि चे इत्यस्य चकारस्य अपि ककारः भवति ची इत्यस्य अपि ककारः भवति तर्हि निकेकायः इति रूपं भवति वस्तुतः रूपं तथा नास्ति तत्र रूपमस्ति एवमस्ति नि अनन्तरं प्रथमचकारस्य ककारः भवति तर्हि के अनन्तरम् इदानीं वृद्धि चै अनन्तरम् आ एवं भवति आयादेशः नि अनन्तरं के अनन्तरं चाय चाय इति भवति पश्यतु निचे नि चे नि क्षम्यतां नि के चा य इति भवति पश्यतु निकेचायः इति रूपं भवति तर्हि एतदर्थमेव आचार्यः सूत्रे आदेः इति उक्तवान् आदेः चकारस्य एव ककारादेशः भवति इति तस्य आशयः आदेः चकारस्य एव अकारादेशः भवति इति गोमयानां निकेचायः इति निकेचायः इत्यस्य कः अर्थः यङ् कस्मिन् अर्थे भवति पुनः पुनः करोति इत्यर्थे भवति यङ् प्रत्ययस्य प्रयोगः कस्मिन् अर्थे अस्ति पुनः पुनः पौनःपुण्यं यत्र भवति तत्र यङ् प्रत्ययः भवति इत्युक्ते पुनः पुनः राशीकरणम् इत्यर्थः पुनः पुनः राशीकरणम् इत्यर्थः गोमयानां पुनः पुनः राशीकरणम् इत्यत्र गोमयानां निकेचायः इति प्रयोगः गोमयानां निकेचायः इति प्रयोगः भवति रैट् एतेन सह वयम् अत्र इदानीं तिष्ठामः एतावदेव अस्ति शान्तिमन्त्रेण